नमस्कार मित्राणि, शुभसन्ध्या। सम्प्रति वयम् अस्माकं सीबीटी परीक्षायाः प्रश्नपत्रस्य विषये किञ्चित् चर्चां कुर्मः। एतत् वीडियो सम्प्रति ये केऽपि पश्यन्ति ते सर्वे सीबीटी परीक्षां दत्तवन्तः। तत्रापि तेषां विषयः आसीत् संस्कृतमेव। परीक्षायाः अनन्तरं बहवः उक्तवन्तः यत् ये प्रश्नाः आसन् ते प्रायः विषयबहिर्भूताः, पाठ्यक्रमबहिर्भूताः आसन् इति। अतः अद्य वयं चर्चां कुर्मः कति प्रश्नाः विषयबहिर्भूताः आसन्, पुनश्च ग्रेस् मार्क् विषये अपि चर्चां कुर्मः, यतोहि एकः अनुच्छेदः न आसीत्। पुनश्च इतोपि केचन प्रश्नाः सन्ति, ये प्रश्नाः खलु अशुद्धाः वर्तन्ते, अतः तेषां विषये अपि चर्चां कुर्मः। पूर्वमेव अस्माकं सविधे प्रश्नपत्रं तु उपलब्धं नासीत् एव, अतः इदानीं सर्वकारस्य वेब्सैट् मध्ये प्रश्नपत्रम् उपलब्धम् अस्ति। पुनश्च उत्तरकुञ्चिका अपि तत्र वर्तते, अतः भवन्तः तत्रापि गत्वा स्वस्य मूल्याङ्कनं कर्तुम् अर्हन्ति। इदानीं वयं चर्चां कुर्मः। प्रत्येकस्य प्रश्नस्य उत्तरं तु वयं जानीमः एव, तथापि तस्य प्रकृतम् उत्तरं किं, तदेव उत्तरं सम्यक् अस्ति अथवा नास्ति इत्यादि विषयेषु अपि चर्चां कुर्मः। तर्हि प्रारम्भिकसमये वयं द्रष्टुं पारयामः अस्माकं पाठ्यक्रमः कीदृशः आसीत्। पाठ्यक्रमानुगुणं प्रश्नाः तु न आसन् एव। पाठ्यक्रमः आसीत् प्रारम्भिकसमये भाषा महत्त्वं, भाषा कौशलम्, अर्थात् संस्कृतभाषायां महत्त्वं पुनश्च कौशलं विषये प्रथम अंशः आसीत्। अत्र प्रश्नानां चर्चाकाले अपि कुर्मः एतस्मिन् विषये। एतदपि भवति यदि भवन्तः एतद् अनुगुणं यदि प्रश्नाः न वर्तन्ते, तथापि वयम् एतस्मिन् विषये तत्रापि अभियोगं कर्तुमपि शक्नुमः। अतः एतत् सर्वं वयम् अत्र चर्चां कुर्मः। प्रारम्भिकविषयः आसीत् भाषा महत्त्वं, भाषा कौशलं। द्वितीयम् आसीत् भाषा शिक्षणसन्दर्भे यत् पद्धतीनां विषये, पद्धतिसन्दर्भात् कियत् प्रश्नाः आसन् चर्चामध्ये पश्यामः। भाषा साहित्यशिक्षणसन्दर्भे यत्र गद्यपाठयोजना, पद्यपाठयोजना, गद्यशिक्षणं, पद्यशिक्षणसन्दर्भे विषयाः आसन्। एतस्मात् सन्दर्भात् कति प्रश्नाः आसन्, नियमः तु 10 इति आसीत्। पुनश्च आसीत् अनुच्छेदः इति गद्यपद्यसन्दर्भात्। गद्यसन्दर्भात् एव केवलं 5 प्रश्नाः आसन्, तत्रापि अनुच्छेदः न आसीत्। पद्यसन्दर्भात् प्रश्नः अपि न आसीत्। पुनश्च व्याकरणभागात् 10 प्रश्नाः आसन् अथवा न आसन्। संस्कृतसाहित्यक्षेत्रे कवीनां दानं सन्दर्भे इत्यादि प्रत्येकस्मिन् विषये अपि चर्चां कुर्मः। कस्मात् सन्दर्भात् कियत् प्रश्नाः आसन्, कियत् किं सम्यक् अस्ति इत्यादि विषये अपि अत्र चर्चामपि कुर्मः। तर्हि सम्प्रति प्रारम्भं कुर्मः एव। प्रथमप्रश्नः अस्ति, भवन्तः अपि अत्र द्रष्टुम् अर्हन्ति। सन्देशकाव्यप्रस्थानं केन समारब्धं। सरलभाषया वयम् अस्य अर्थमपि ज्ञातुं पारयामः। सन्देश अर्थात् दूतकाव्यस्य प्रारम्भः कः करोति इति प्रश्नः अस्ति। भासेन, माघेन, अश्वघोषेण, कालिदासेन इति। एवं प्रकारेण 4 विकल्पाः सन्ति। सर्वे जानीमः अपि दूतकाव्यस्य आरम्भः एव कालिदासः करोति। अतः अत्र संस्कृतकवीनां सन्दर्भात् एकः प्रश्नः भवति, कादम्बरीपदस्य अर्थः कः इति। अयं प्रश्नः अपि कदाचित् पाठ्यक्रमबहिर्भूतः इति अपि वक्तुं शक्नुमः, यतोहि तत्र नियमः केवलम् आसीत् संस्कृतकवीनां संस्कृतसाहित्यक्षेत्रे दानम् इति। तथापि तावत् कष्टः प्रश्नः नास्ति, अतः एतस्मिन् सन्दर्भे अभियोगं न भवति। कादम्बरीपदस्य अर्थं भवति मदिरा। अग्रे गच्छामः। तृतीयप्रश्नः अस्ति, का कृतिः भासविरचिता नास्ति। विषयेऽस्मिन् वयमपि पूर्वं बहुवारमपि चर्चां कृतवन्तः, अतः अयं तृतीयभागः भवति, अर्थात् पूर्वं वयं बहुवारं भाषस्य सन्दर्भे चर्चां कृतवन्तः। 4 विकल्पः, चारुदत्तं, कर्णभारं, वासवदत्त प्रतिमानाटकम्। अत्र प्रथमविकल्पः, पुनश्च प्रथमविकल्पः, द्वितीयविकल्पः, अन्ते अस्ति चतुर्थविकल्पः। एते त्रयः एव वर्तन्ते भाषस्य कृतयः, किन्तु वासवदत्ता इति या अस्ति सा भाषस्य कृतिः नास्ति, जानीमः एव। अग्रे गच्छामः। अतः अयं तृतीयप्रश्नः भवति। इदानीं पर्यन्तं वयं दृष्टवन्तः संस्कृतसाहित्यक्षेत्रे कवीनां सन्दर्भात् 3 प्रश्नाः एव सन्ति। अग्रिमप्रश्नः अस्ति, समुच्चभाषा उपगमः कः। समुच्चभाषा उपगमः कः इति। विकल्पाः सन्ति। भाषा अधिगमस्य आरम्भः भवति लघुतमेन एकेन वर्णमालायाः अक्षरेण इति। यदा विद्यार्थीनां भाषा अधिगमः भवति, भाषिकखण्डानाम् अनन्तरं ते वर्णानाम् अक्षराणां च बोधं कुर्वन्ति। छात्राणां भाषा अधिगमः भवति अक्षरध्वनिज्ञान अनन्तरं शब्दानां शब्दसमूहानां वाक्यानां च ज्ञानेन इति अवधारणा। सर्वा भाषा समानमार्गेण एव
अधिगम्यन्ते। अत्र समुचितविकल्पः भवति द्वितीयविकल्पः, अर्थात् यदा विद्यार्थिनां भाषा अधिगमः भवति, अर्थात् ते यदा भाषां जानन्ति, भाषिकखण्डानाम् अनन्तरं ते वर्णानाम् अक्षराणां च अपि किं कुर्वन्ति, तेषां बोधम् अपि भवति। ते लघुरूपेण यदा भाषां, लघुबालः यः अस्ति सः यदा भाषां सामान्यरूपेण जानाति, अनन्तरं सः किं करोति, वर्णानाम् अक्षराणां च बोधं कुर्वन्ति, अर्थात् द्वितीय अधिगमः तस्य भवति। अर्थात् कथनात् परं सः वदति इति वक्तुं शक्नुमः। कथनात् परं वदति न, कथनात् परं तस्य पठनस्य आरम्भः भवति एव। प्रारम्भिकसमये अत्र सः भाषाम् अधिगच्छति, अर्थात् सः भाषां वक्तुं समर्थः भवति, अनन्तरम् अत्र तस्य पाठनक्रियां प्रारम्भः भवति। अतः अत्र समुचितविकल्पः भवति द्वितीयविकल्पः एव। अग्रिमप्रश्नः, अयं प्रश्नः भवन्तः ज्ञातवन्तः एव, कस्मात् सन्दर्भात् अस्ति इत्युक्ते प्रथमसन्दर्भात् एव अस्ति, अर्थात् श्रवणकौशलसन्दर्भात्, श्रवणभाषणकौशलपठनकौशलात् एव प्रश्नः अस्ति। अतः प्रथम यूनिट्तः अपि एकः प्रश्नः अभवत्। अग्रिमप्रश्नः अस्ति, गम्भीरं श्रवणं भवति, गम्भीरं श्रवणं किं भवति? ध्यानेन सह, अनुशासनेन सह, असहिष्णुतया सह, धैर्येण सह। समुचितविकल्पः भवति अत्र ध्यानेन सह। श्रवणकौशलात् एव अयं प्रश्नः अस्ति, चयनात्मकश्रवणस्य अन्तर्भुक्तः भवति। अग्रिमं प्रश्नं प्रति गच्छामः। अतः भाषाकौशलात् अपि प्रश्नद्वयम् अभवत्। ध्वन्यात्मकसचेतनतायाः आधिक्येन सम्बन्धः अस्ति श्रवणक्षमतायाः, लेखनक्षमतायाः, सम्भाषणक्षमतायाः सह, पठनक्षमतायाः सह। अत्र सम्यक् उत्तरं भवति अन्तिमविकल्पः इति अत्र उल्लिखितः अस्ति। ध्वन्यात्मकसचेतना अर्थात् भवति यत्र ध्वनिः भवति तत्र तु अस्माकं पठनं कदापि न सम्भवति। अतः ध्वन्यात्मकसचेतना अधिक कुत्र आवश्यकं भवति? अत्र समुचितविकल्पः भवति पठनक्षमतायाः। पठनक्षेत्रे यदि वयं विकासं कर्तुम् इच्छामः तर्हि यत्र ध्वनिः न भवति तत्र गत्वा पठितुं वयं शक्नुमः। इदानीं दृष्टवन्तः एव भाषाकौशलात् प्रश्नत्रयः, पुनश्च कवीनां सन्दर्भात् अपि प्रश्नत्रयः। अग्रे अस्ति व्याकरणसन्दर्भात्। स्वागतम् इति सन्धिविच्छेदं भवति, सु प्लस् आगतम्, अत्र संशयः केषामपि नास्ति। तत् व्याकरणसन्दर्भात् अपि इदानीम् एकः प्रश्नः अभवत्। अग्रे पश्यामः। नमन् नामो खुस्मि नमो चोम्स्काय मतानुसारे भाषाशिक्षणे बालानां सहजतया दक्षता च भवति। अहं तु एतद् प्रथमवारमेव शृणोमि, एतस्य नाम अहं प्रथमवारं शृणोमि। अहं भिन्नभिन्नसंस्कृतपुस्तकानामपि अध्ययनं कृतवान्। संस्कृतशिक्षणसन्दर्भे ये केपि नाम किं पुस्तकानि सन्ति यानि कानि अपि, कुत्रापि एतस्य नामस्य दर्शनमेव न प्राप्तवान्। प्रथमवारमेव एतस्य नाम अत्र अहं पश्यामि। नामोच्चस्मि मतानुसारं भाषाशिक्षणे बालानां सहजतया दक्षता च भवति। विकल्पाः सन्ति अधिग्रहणस्य, अनुवादस्य, भाषान्तरस्य, अनुकरणस्य। उत्तरं तु जानन्ति, यतोहि तत्र उपलब्धः अस्ति एव। अत्र सम्यक् विकल्पः भवति अधिग्रहणस्य। एतस्य मतानुसारेण भाषाशिक्षणस्य दक्षता कुत्र बुद्धिः भवति एवं प्रश्नः अस्ति एव। सम्प्रति चिन्तयामि एषः प्रश्नः कस्मिन् सन्दर्भे गच्छति इति। भाषाशिक्षणे अर्थात् कस्मिन् सन्दर्भे योजयामः, अर्थात् अयं प्रश्नः विषयबहिस्तः एव अस्ति, यतोहि एतादृशः प्रश्नः अपि नास्ति। अधिगमसन्दर्भे प्रश्नः तु भवितुं न अर्हति। अतः अयं प्रश्नः विषयबहिर्भूतः एव वर्तते। अतः भवन्तः एतदपि वक्तुम् अर्हन्ति यत् अयं प्रश्नः विषयबहिर्भूतः इति। अग्रे गच्छामः। छात्राणां संस्कृतभाषादक्षतायाः परीक्षणं कर्तुं शिक्षिका एकं परिच्छेदं ददाति। तस्मिन् परिच्छेदे पञ्चमं शून्यं सा रिक्तस्थानं पूरयितुं छात्रान् निर्दिशति। एवं प्रकारेण परीक्षाविधिः भवति। पूर्वमपि वयं परीक्षण पुनश्च मूल्याङ्कनसन्दर्भे चर्चां कृतवन्तः, किन्तु कदापि वयं एतावत् एव चर्चामपि न कृतवन्तः। अत्र तथैव समस्यात्मकप्रश्नः एव अस्ति। शब्दज्ञानपरीक्षा करोति अवबोधपूर्वकं पठनम् इति, पुनश्च क्लोज् परीक्षा इति। अग्रे अस्ति अर्धस्थानपूरणम् इति। प्रायः विकल्प प्रथमः, द्वितीयः, चतुर्थः विकल्पस्य नाम अस्माकं बहुवारे प्रयोगः भवति, किन्तु क्लोज् परीक्षा का इति तु कदापि वयमपि न श्रुतवन्तः इति मन्ये। यदि कश्चन जानाति चेत् कमेण्ट् बाक्स् मध्ये अपि लिखतु क्लोज् परीक्षा इत्युक्ते का इति। अत्र सम्यक् विकल्पः भवति तृतीयविकल्पः एव। अयं भागः अपि भवति गद्यपद्यशिक्षणसन्दर्भात् एव भवति। अतः अत्रापि एकम् अङ्कं गच्छति एव।
इदानीं पर्यन्तं वयं चर्चां कृतवन्तः प्रायः एकः प्रश्नः इदानीं पर्यन्तं विषयबहिर्भूतः इति। भवन्तः तादृत्य अपि तत्र अभियोगं कर्तुम् अर्हन्ति। हर्षचरितम् अस्ति, हर्षचरितम् एका का अस्ति? आख्यायिका, परिकथा, कथा, कथानिका। सम्यक् उत्तरं तु जानन्ति एव, हर्षचरितम् एका आख्यायिका वर्तते। अतः संस्कृतकवीनां दानक्षेत्रे इतोपि एकम् अङ्कं गच्छति। अग्रे चर्चां कुर्मः। षड्शब्दस्य नपुंसकलिङ्गे षष्ट्यां रूपं किम्? वक्तुं शक्नुमः व्याकरणसन्दर्भात् एव अस्ति। पूर्वमपि एकं व्याकरणसन्दर्भात् आसीत्, इदानीं द्वितीयप्रश्नः वर्तते। अयं प्रश्नः, षड् शब्दस्य नपुंसकलिङ्गे षष्ट्यां रूपं किं? षड्सु षण्णां षड्णां षड्सु इति। समुचितविकल्पं ये जानन्ति वदन्तु, प्रायः जानन्ति एव। अत्र सम्यक् उत्तरं भवति षण्णामम्। व्याकरणसन्दर्भात् इतोपि एकः प्रश्नः अभवत्। अग्रिमः प्रश्नः अस्ति, त्रयः पुत्रः आसन् इत्यत्र शून्यस्थाने शुद्धम् अस्ति, कोऽपि नास्ति, महाराज्ञः, महाराज्ञस्य, महाराजस्य इति। एवं प्रकारेण चत्वारः विकल्पाः सन्ति। अत्र वयमपि जानीमः, अत्र शुद्धम् उत्तरं भवति महाराजस्य इति। इदानीं ज्ञातवन्तः यत् इतोपि एकः प्रश्नः व्याकरणसन्दर्भात् अभवत् इति। अर्थात् त्रयः प्रश्नाः इदानीं व्याकरणसन्दर्भात्, पुनश्च शिक्षणकौशलसन्दर्भात् प्रश्नत्रयं, पुनश्च गद्यपद्यशिक्षणसन्दर्भात् एकः प्रश्नः, कवीनां सन्दर्भात् प्रश्नचतुष्टयः, इतोपि विषयबहिर्भूतः एकः प्रश्नः। अधोलिखितेषु का उक्तिः समीचीना अस्ति? विरामचिह्नानि वाक्यार्थबोधे साहाय्यं कुर्वन्ति, अन्यथा वाक्यार्थबोधे विरामचिह्नानां कोऽपि प्रभावः नास्ति, पाठस्य पठनसमये विरामचिह्नानि प्रवाहे बाधाम् उत्पादयन्ति, पाठस्य सौन्दर्यबुद्ध्यौ विरामचिह्नानां साहाय्यं भवति। उत्तरं तु जानीमः वयं, विरामचिह्नानि वाक्यार्थबोधे साहाय्यं कुर्वन्ति। अयं प्रश्नः वयं वक्तुं शक्नुमः श्रवण नाम कौशलसन्दर्भात् एव अस्ति। विरामचिह्नानां प्रयोगं कृत्वा एव पाठनीयं, येन ते वाक्यस्य अर्थं वयं ज्ञातुं पारयामः। अतः इतोपि भाषाकौशलानां सन्दर्भात् एकः प्रश्नः भवति। अत्र सम्यक् उत्तरं प्रथमः भवति एव। यदि कुत्र भवन्तः इतोपि स्पष्टतां ज्ञातुम् इच्छन्ति, तस्य प्रश्नस्य क्रमिकसङ्ख्या भवन्तः कामेण्ट् बाक्स् मध्ये लिखन्तु। तस्य प्रश्नस्य स्पष्टताम् अहम् अग्रिमदिवसे निश्चयेन करिष्यामि। बालानां भाषायाः अधिग्रहणं किम् अधिकं सहायकं भवति? शुद्धानाम् उच्चारितशब्दानां वाक्यानां वा पुनः अभ्यासं कर्तुं बालेभ्यः निर्देशः, गृहपरिसरे च ज्येष्ठानां वार्तालापस्य श्रवणम्, अन्यबालैः सह क्रीडा, गृहस्य वातावरणं यत्र अधिकं भाषितं बालाय अनुमतिः न दीयते। एवं प्रकारेण चत्वारः विकल्पाः सन्ति। केवलं विकल्पान् शीघ्रातिशीघ्रं वदामि। सामान्यरूपेण यदि चिन्तयामः, बालानां भाषाज्ञानाय सर्वाधिकसहायकः कः भवति? सर्वाधिकसहायकः भवति तेषां मित्राणि एव। मित्रैः साकं कदा मिलति? यदा क्रीडति सः। अतः समुचितविकल्पः भवति अन्ये बालैः सह यदा क्रीडति तदा एव तस्य भाषा इतोपि शुद्धतां भवति। इतोपि अयं प्रश्नः भवति नाम भाषाशिक्षण अर्थात् भाषाकौशलसन्दर्भात् एव। अतः इतोपि एकः प्रश्नः तत्रैव गच्छति। इदानीं पर्यन्तं भवन्तः द्रष्टुमर्हन्ति पद्धतिसन्दर्भात् एकः अपि प्रश्नः नास्ति। मौखिकभाषणकौशलस्य विकासार्थं कः सर्वाधिक उपयोगी प्रयोगः? अर्थात् मौखिकाय कः भाषणकौशलाय अथवा सम्भाषणाय कः उपयुक्तिकौशलं भवति वा सर्वाधिक उपयोगी अस्ति? कवितानां पठनम् एकलसामूहिकं च, शिक्षकस्य पठनानन्तरं पाठ्यपुस्तकस्य एकस्य पाठस्य सामूहिकरूपेण पठनं, पुनश्च नाट्य अभिनयेन सहभागः, शिक्षकम् अनुसामूहिकरूपेण शब्दानां शुद्ध उच्चारणस्य अभ्यासः। चत्वारः विकल्पाः सन्ति एव। समुचित उत्तरं तु प्रायः जानन्ति एव। अत्र प्रायः भवन्तः अपि द्रष्टुम् अर्हन्ति, अयं प्रश्नः गद्यपद्यशिक्षणसन्दर्भात् एव अस्ति। कवितानां पठनम् एकलं सामूहिकं च कुत्र भवति इत्युक्ते एतद्भवति शिक्षकः करोति एव। तद्भवति आदर्शवाचनम् इति वक्तुम् अर्हामः। शिक्षकस्य पठनानन्तरं पाठ्यपुस्तकस्य एकस्य पाठस्य सामूहिकरूपेण पठनम्, एतद् अनुवाचनं भवति अथवा सामूहिकवाचनं वक्तुं शक्नुमः। नाट्य अभिनयेन सहभागः अत्र समुचितविकल्पः भवति। अग्रे अस्ति शिक्षकम् अनुसामूहिकरूपेण शब्दानां शुद्ध उच्चारणस्य अभ्यासः, काठिन्यनिवारणं भवति। अहं तु एतस्य उत्तरं सम्यक् रूपेण द्वितीयः इति चिन्तयामि, किन्तु अत्र तु तृतीय उत्तरः एव सम्यक् इति अत्र लिखितमस्ति। एतस्य यदि शुद्धम् उत्तरं तु अन्य कुतः चित् अहं प्राप्नोमि चेत् अहम् अवश्यं टेलिग्राम् मध्ये संस्थापयिष्यामि।
अयं प्रश्नः अपि वर्तते गद्यपद्यशिक्षणात् एव, अतः गद्यपद्यशिक्षणे एकः प्रश्नः भवति। कदा समुद्रः अण्डानि अपजहारः? प्रश्नः अनुच्छेदसन्दर्भात् अस्ति। एकः प्रश्नः अस्ति अनुच्छेदसन्दर्भात्, किन्तु अनुच्छेदः स्वयम् उपलब्धः नास्ति, अतः अत्र इतोपि एकः ग्रेस् मार्क् भवितुम् अर्हति। अतः इदानीं ग्रेस् मार्क् द्वयम् इति भवन्तः चिन्तयन्तु। हा प्लस् 3 किं भवति? हा प्लस् 3 किं भवति? हानि, हननः, हतः, ह्रतः इति। हनन् तु न जानामि, हतः त प्रत्ययस्य प्रयोगः भवति। अत्र सम्यक् उत्तरं भवति हानिः इति। अतः व्याकरणसन्दर्भात् इतोपि एकः प्रश्नः, 4 प्रश्नः व्याकरणसन्दर्भात् एव अस्ति, 5 प्रश्नः भाषाशिक्षणकौशलात् एव वर्तते, प्रश्नद्वयं गद्यपद्यसन्दर्भात् एव अस्ति। इतोपि ग्रेस् मार्क् द्वयम् इदानीं पर्यन्तं वर्तते। प्रश्नः एकः, प्रश्नभारद्वयम् अभवत्। सः फलानि आनयति इत्यत्र शुद्धम् अस्ति। सः फलानि आनयति, अत्र किं शुद्धम् अस्ति? अयं प्रश्नः व्याकरणसन्दर्भात् एव अस्ति। पञ्चानि, पञ्चं, पञ्च, पञ्चत पूर्वम् उक्तवान् एव, अत्र सम्यक् उत्तरं भवति। सः पञ्चफलानि आनयति। अग्रिमः प्रश्नः, अयं प्रश्नः अपि व्याकरणसन्दर्भात् एव अस्ति। इदानीं वयं द्रष्टुं पारयामः व्याकरणसन्दर्भात् 5 प्रश्नः अभवन् एव। अवलीढः केन सिद्धम्? अवलीढः शब्दः केन सिद्धं भवति? अयं प्रश्नः अपि व्याकरणसन्दर्भात् एव अस्ति, किन्तु तत्रापि संशयः अस्ति। प्रश्नः व्याकरणसन्दर्भात् अस्ति अथवा यः अनुच्छेदः अस्ति तस्य एव भागः भवति। अतः वयं ज्ञातुं पारयामः अयं प्रश्नः अपि कदाचित् ग्रेस् भवितुम् अर्हति, अन्यथा एतस्य उत्तरं सर्वकारस्य कथनानुगुणं डी एव भवति, अवलीढ युक्तत्त इति। अग्रिमः प्रश्नं प्रति गच्छामः। बालानां संस्कृतभाषादक्षतायाः आकलने किं न्यूनं प्रभावकारी भवति? पुनश्च प्रश्नः अस्ति भाषाशिक्षणकौशलात् एव अस्ति, अर्थात् ये पठनकौशलं लेखनकौशलं तस्मात् सन्दर्भात् एव अस्ति। बालानां संस्कृतभाषादक्षता आकलने किं न्यूनं प्रभावकारी भवति? कथाकथनं, श्रुतलेखनं, पुनश्च गीतश्रवणं, कथालेखनं, 4 विकल्पाः सन्ति। एतस्य सम्यक् उत्तरमपि सर्वे जानन्ति एव। श्रुतलेखनमेव किं भवति? छात्राणां भाषादक्षतायाः आकलनं पुनश्च ज्ञातुं वयं पारयामः, तेषां ज्ञानं कियत् अस्ति तदेव वयं ज्ञातुं पारयामः। अतः इतोपि एकः प्रश्नः भवति। 6 प्रश्नाः इदानीं व्याकरणसन्दर्भात्, 5 प्रश्नाः व्याकरणसन्दर्भात्, पुनश्च 6 प्रश्नाः भाषणकौशलसन्दर्भात् एव अभवत्। लेखनं न महत्त्वं भवति, भवन्तः द्रष्टुं पारयन्ति अत्र लेखनं प्रश्नः एव स्वयम् अशुद्धम् अस्ति, एवं प्रकारेण न भवति। अत्र उपरि एव अनुस्वारः आगच्छति, किन्तु अत्र ग्रेस् भवन्तः न प्राप्स्यन्ति। लेखनं न महत्त्वपूर्णं भवति। व्याख्यानसमये टिप्पणीलेखनं, कस्यचित् कार्यक्रमस्य कृते योजनापत्रलेखनं, सारांशलेखनं, पठनसमये टिप्पणीलेखनं। कदाचित् अयं प्रश्नः अपि अहम् अशुद्धम् इति चिन्तयामि। अत्र तु विकल्परूपेण अत्र नाम कस्यचित् कार्यक्रमस्य कृते यदा वयं लेखनं कुर्मः तदा लेखनस्य महत्त्वं नास्ति इति तु वक्तुं न पारयामि, यतोहि यदा कार्यक्रमः अर्थात् डैग्राम् यदा कुर्मः वयं तस्मिन् काले तु लेखनस्य आवश्यकता भवति एव, कदा किं करणीयम् इत्यादि सर्वं तु आवश्यकता भवति एव। किन्तु अत्र लेखनकौशलात् प्रश्नः अस्ति, अतः अत्र समुचित उत्तरं भवति एव द्वितीयविकल्प एव, अतः अत्र सम्यक् उत्तरं भवति द्वितीयः एव। अतः पुनश्च भाषाशिक्षणकौशलात् अर्थात् कौशलानां सन्दर्भे 7 प्रश्नः इदानीं पर्यन्तं सञ्जातः। कदा बालाः सहजतया भाषायाः अधिग्रहणं कुर्वन्ति? यदा एकान्त्येन इलेक्ट्रानिक् माध्यमेन मुद्रिकाप्रसारणमाध्यमेन च परिवेष्टिताः भवन्ति, यदा एकस्मिन् काले एकया एव भाषया परिचिताः भवन्ति, यदा अनेकाभिः भाषाभिः परिचिताः भवन्ति, यासम् उपस्थितेषां व्यवह्रिते वातावरणे अस्ति, यदा तस्याः भाषायाः व्याकरणसंरचनाभिः सह परिचिताः भवन्ति। अत्र समुचितविकल्पः भवति तृतीयविकल्पः, यतोहि यदा सः बालः अनेकाभिः भाषाभिः सह परिचितः भवति, पुनश्च येषाम् आवश्यकता स्वस्य वातावरणेन सह भवति, तदा सः किं करोति? सहजतया भाषा अधिग्रहणं कर्तुं समर्थः भवति, अर्थात् परिवेशात् एव सः अधिकं भाषां जानाति इति अत्र वदति। अतः भाषाशिक्षणकौशलात् पुनः एकः प्रश्नः भवति। अतः 8 प्रश्नाः इदानीं पर्यन्तं केवलं भाषाशिक्षणकौशलात् एव अस्ति। आगमनात्मकपद्धतेः कः लाभः?
आगमनपद्धतिः इत्युक्ते भवति आरोहपद्धतिः अथवा मनोविज्ञानिपद्धतिः इति वक्तुं शक्नुमः, आविष्कारपद्धतिः वक्तुं शक्नुमः। आगमनपद्धतिविषये कुत्रापि उल्लेखः नास्ति सम्पूर्णपाठ्यक्रमे। तस्य अपरः नाम यः नाम उत्कले व्यवहारः भवति, सः एव नाम अत्र व्यवहारः भवति। आगमन इति न, तस्य नाम आरोह इति सम्पूर्ण उत्कले व्यवहारः भवति, किन्तु अत्र आगमनपद्धतिः इति उल्लिखितः अस्ति। ग्रेस् अत्र भवन्तः प्राप्तुं न अर्हन्ति। पद्धतिसन्दर्भात् एकः प्रश्नः इदानीं भवन्तः द्रष्टुम् अर्हन्ति। एतस्य समुचित उत्तरं किं भवति वयम् अत्र पश्यामः। अत्र समुचित उत्तरं भवति रटनाभ्यासः अभावः भवति। जानीमः एव, यदा चालयामः वयम् आरोहपद्धतिद्वारा कक्ष्यां, तदा छात्राः रटनं न कुर्वन्ति सूत्रम्। अवरोहपद्धतिद्वारा अथवा निगमनपद्धतिद्वारा एव तेषां कक्षा नाम तत्र रटनस्य आवश्यकता भवति। इदानीम् एकः प्रश्नः एव पद्धतितः एव अस्ति। अग्रे पश्यामः। उपचारात्मकशिक्षणपद्धतिः भवति या समस्याः प्रति भाषासिद्धान्तज्ञानं प्रददाति, या समस्यानाम् अभिज्ञानार्थम् अपेक्षितकाठिन्यस्य स्तरं वर्धयति, या समस्यानां समाधाने साफल्यं प्रति प्रापयति, या व्यतिक्रमेण समस्यानां प्रस्तुतिं करोति। समुचित उत्तरमपि भवन्तः प्रायः जानन्ति। अहम् अधिकमपि स्पष्टताम् अत्र न करोमि, यतोहि अधिकः कालः अपि गच्छति। समुचितम् उत्तरं भवति तृतीयविकल्पः एव। उपचारात्मकशिक्षणपद्धतिः कुतः एव अस्ति अहमपि न जानामि। शिक्षणपद्धतिः इति लिखितं तु अस्ति, किन्तु उपचारात्मकशिक्षणपद्धतिः विषये सम्पूर्णपाठ्यक्रमे उल्लिखितः एव नास्ति। अतः कदाचित् अयं प्रश्नः अपि ग्रेस् अपि भवितुम् अर्हति। इदानीं पर्यन्तं ग्रेस् मार्क् 2 इति भवन्तः चिन्तयन्तु। 3, क्षम्यतां 2 नास्ति, 3 अभवत्। प्रत्येकस्याः भाषायाः एकं स्वीक्रियं व्याकरणम् अस्ति, येन प्रत्येकभाषा भवति लिपिबद्धा, नियमबद्धा, अनियमबद्धा कोऽपि नास्ति। अत्यन्तसरलः प्रश्नः एव भवति। अयं प्रश्नः अपि भाषायाः महत्त्वसन्दर्भात् अस्ति। अतः इदानीं पर्यन्तं 8 प्रश्नाः एव भाषामहत्त्वसन्दर्भात् एव अभवत्। अत्र समुचितम् उत्तरं किं भवति नाम, प्रत्येकस्य भाषा यदि स्वस्य व्याकरणकारणात् सा भाषा नियमयुक्ता एव भवति। अग्रे गच्छामः। भवन्तः अपि किञ्चित् चिन्तयन्तु, भवन्तः कियत् अङ्कान् अपि आगच्छेत् तदपि कामेण्ट् बाक्स् मध्ये अपि लिखतु। शिक्षकः एकं पाठं स्वगत्या पठति, विद्यार्थिनः समूहेषु विभज्य मुख्यबिन्दून् आदाय तस्य पुनः निर्माणं कुर्वन्ति। एवं विधि कार्यम् अस्ति। पारस्परिकश्रुतलेख, व्याकरणश्रुतलेख, श्रुतलेख, कार्यस्य पुनः लेख। उत्तरं भवन्तः वक्तुम् अर्हन्ति एव। अत्र व्याकरणश्रुतलेखः इति। इदानीम् इतोपि एकः प्रश्नः, अर्थात् इदानीं पर्यन्तं 9 प्रश्नाः केवलं भाषाशिक्षणकौशलात् एव अस्ति। दत्तदृष्टिः व्यासवाक्येन सह समासशुद्धम् अस्ति। अयं प्रश्नः अपि विषयबहिर्भूतः वर्तते, यतोहि समासः कदापि व्याकरणसन्दर्भे अस्माकं नास्ति। समासः भवति सर्वदा आगच्छति अनुच्छेदसन्दर्भात्। अतः अयं प्रश्नः अपि विषयबहिर्भूतः भवति एव। अतः अत्र भवन्तः एकम् अङ्कम् अपि भवन्तः प्राप्तुम् अर्हन्ति। किन्तु तथैव यदि अत्र समीचीनं विकल्पं यदि चितवन्तः, तत्र भवन्तः अङ्कान् प्राप्तुम् अपि अर्हन्ति। अग्रे गच्छामः अग्रिमं प्रश्नं प्रति। इदानीं पर्यन्तं 4 अङ्कः ग्रेस् अभवत्। संस्कृतसम्भाषणसमये उचितेन उच्चारणेन सह समुचितशब्दानां समुचितक्रमेण प्रयोगः कथ्यते। अर्थात् उच्चारणेन सह पुनश्च शब्दानां समुचित यदा वयं प्रयोगं कुर्मः तदा सा का भवति इति प्रश्नः अस्ति। संकेतभाषा, प्रायोगिक आधारितभाषा, भाषाव्यापारः, सम्भाषणप्रक्रिया। अत्र समुचितविकल्पः भवति सम्भाषणप्रक्रिया एव। यदा भाषां जानीमः, तस्य उच्चारणं जानीमः, तस्य सम्यक् व्यवहारं कुर्मः, तदा सम्भाषणप्रक्रिया एव सा भवति। इतोपि इदानीं 10 अङ्काः इति वक्तुं शक्नुमः। 10 प्रश्नाः भाषणकौशलात् एव अथवा भाषाशिक्षणकौशलात् अभवत् एव। यथा तत्र भाषामहत्त्वं, पुनश्च पठनं, भाषणं, लेखनम् इत्यादि सन्दर्भे प्रश्नः जातः एव। लेखनस्य प्रक्रिया उपगमस्य लक्ष्यम् अस्ति। केवलं प्रक्रियायाम्, उभयप्रक्रियायां, परिणामे च केवलं परिणामे सुन्दरहस्ताक्षरप्रयोगे। पुनश्च प्रश्नः अस्ति, यतोहि केवलं 10 प्रश्नाः भाषाशिक्षणकौशलात् भवेत् इति अत्र नियमः अस्ति। पूर्वमपि अत्र भवन्तः पश्यन्तु पाठ्यक्रमः, अत्र नियमः एव अस्ति, अत्र 10 प्रश्नाः भवितव्या इति। किन्तु इदानीं पर्यन्तं 10 प्रश्नाः सञ्जातः, पुनश्च अयं प्रश्नः 11-प्रश्नः वर्तते। अतः अत्रापि भवन्तः यदि वदन्ति ग्रेस् अपि अत्रैव भवितुमपि अर्हति एव। अतः अयं प्रश्नः 11-प्रश्नः। अत्र अयं प्रश्नः अपि
विषयबहिर्भूत अत्र भवन्तः एकम् अङ्कान् अपि तत्र वक्तुमपि अर्हन्ति। अत्र किन्तु समुचित उत्तरम् उभयं प्रक्रियां परिणामे च इति शुद्धम् उत्तरं भवति। इदानीं पर्यन्तम् अहम् उक्तवान् पञ्चप्रश्नः सञ्जातः। अग्रे टिट्टिभिः प्रसवस्थानं शून्यं दृष्ट्वा किं कृतवती? अयं प्रश्नः अपि विषयबहिर्भूतः अस्ति, अनुच्छेदः नास्ति, प्रश्नः अस्ति, अतः अत्रापि एकः अङ्कः। इदानीं पर्यन्तं 6 अङ्कान् एव अत्र अभवत्। अग्रिमप्रश्नः भाषाशिक्षणे दृश्यसामग्रीणां महत्त्वं कुत्र भवति? महत्त्वमध्ये ता पुनः ता आगच्छति। प्रश्नकाले अपि किञ्चित् अस्माकं ध्यानं दातव्यं। न वदामः अत्र टङ्कणदोषः अस्ति इति तु केवलं वदामि अहं। भाषाशिक्षणे दृश्यसामग्रीणां महत्त्वं कुत्र भवति? शुद्धपठनार्थं, लेखनार्थे, शुद्ध उच्चारणार्थे, सर्वमपि। समुचित उत्तरं तु सर्वे जानीमः एव वयम्। अत्र समुचित उत्तरं शुद्ध उच्चारणाय एव दृश्यसामग्रीणाम् आवश्यकं भवति। यदि भवन्तः शिक्षाशास्त्रे कृतवन्तः तर्हि तत्रापि एतस्यां यन्त्राणां प्रयोगं भवति। उच्चारणज्ञानाय दृश्यश्रव्य उपकरणानाम् अपि प्रयोगं कुर्वन्ति एव। अतः पुनश्च प्रश्नः अस्ति कस्मात् सन्दर्भात् इत्युक्ते भाषाशिक्षणसन्दर्भात्। अयं प्रश्नः तत्र 12-प्रश्नः भवति, अतः 7 प्रश्नाः इदानीं पर्यन्तं ग्रेस् इति भवन्तः चिन्तयन्तु। अग्रिमप्रश्नः समावेशिकक्षायां भाषाशिक्षकः अध्यापनसमये किं करोति? विकल्पाः तु सन्ति एव, भवन्तः जानन्ति। विकल्पान् विषये अहम् अत्र पुनः एकवारं न वदामि। अत्र सम्यक् उत्तरं भवति भिन्नायाः अधिगमशैल्या उपयोगं कृत्वा तेषाम् अधिगमप्रक्रियां सहयोगं करोति। अयं प्रश्नः कस्मात् सन्दर्भात् अथवा कस्मिन् भागे अस्ति अहं स्वयमपि ज्ञातुं न पारयामि, यतोहि पद्यशिक्षणे तु नास्ति एव। पुनश्च भाषाशिक्षणमहत्त्वसन्दर्भे अपि न समागच्छति, पद्धतिसन्दर्भे अपि नास्ति। अतः प्रश्नः अपि विषयबहिर्भूतः अस्ति। सांस्क्रिट् पेडागोजी इति वक्तुं शक्नुमः, तस्मात् सन्दर्भात् वर्तते। अतः इदानीम् 8 प्रश्नाः अभवन्। ये प्रश्नाः विषयबहिर्भूताः सन्ति। पुनः व्याकरणसन्दर्भात् प्रश्नः वर्तते डेस् मित्रम् इत्यस्य शून्यस्थानं शुद्धं सरलः एकम् इति। अतः व्याकरणसन्दर्भात् प्रश्नः इदानीं 6 प्रश्नाः व्याकरणसन्दर्भात् अभवन् एव। अग्रिमप्रश्नः बालाः तां भाषां बहु शीघ्रं शिक्षयन्ति यस्य व्याकरणं सा न जानाति इति कस्य उक्तिः इयं? भवन्तः वक्तुं अर्हन्ति एव। लॉर्ड स्पीड इत्यस्य, महर्षि पतञ्जलेः, पुनश्च जीन् पिगड इत्यस्य, पुनश्च लॉर्ड मेकाले। हाँ, 18शताब्द्यां भारतीयशिक्षामध्ये परिवर्तनं जातं। परम्परापद्धतिः तत्र न्यूनं भवति, गच्छति। किन्तु एतस्य लॉर्ड मेकाले इत्यस्य अत्र उक्तिः अस्ति इति कदापि न प्राप्तवन्तः, कुत्रापि न श्रुतवन्तः। यदि अयं प्रश्नः तस्मात् सन्दर्भात् भवति, शिक्षणसन्दर्भात्, पद्धतिसन्दर्भात् आगच्छति, तर्हि अयं प्रश्नः द्वितीयः प्रश्नः इति वक्तुं तत्रापि पारयामः। कदाचित् अयं प्रश्नः अपि विषयबहिर्भूतः भवति, तथापि कदाचित् अत्यधिकविषयमध्ये प्रवेशं कृतवान् इति चिन्तयित्वा प्रश्नं वयं पद्धतिसन्दर्भे स्थापयितुम् अर्हामः। भाषायां दक्षतायाः कृते किं सर्वाधिकं महत्त्वपूर्णं? शुद्ध उच्चारणेन सह पठनम्। उत्तरमेव केवलम् अहम् अत्र स्पष्टतां करोमि। अत्र सम्यक् उत्तरं भवति स्वल्पमूल्यानां विनामूल्यानां वा शिक्षणसामग्रीणाम् उपयोगः। अत्र सम्यक् उत्तरं भवति। पुनश्च प्रश्नः कस्मात् सन्दर्भात् अस्ति इत्युक्ते अयं प्रश्नः अपि भाषणशिक्षणकौशलात् एव अस्ति। अतः एषः अपि प्रश्नः विषयबहिर्भूतः भवति। अतः 9 प्रश्नाः इदानीं पर्यन्तं वयं वक्तुं शक्नुमः। यतोहि नियमः अस्ति एव अस्माकं यत् पाठ्यक्रमे एव नियमः भवति यद् एतस्मात् अर्थात् भाषामहत्त्वम् अथवा भाषाकौशलात् 10 प्रश्नाः भवितव्यम् इति। किन्तु इदानीं पर्यन्तं बहवः प्रश्नाः एतस्मात् सन्दर्भात् अभवन् एव। पुनश्च प्रश्नः भाषाशिक्षण उद्देश्यं नास्ति। अयं प्रश्नः अपि पुनः तथैव अस्ति। भाषाशिक्षण अर्थात् भाषाकौशलसन्दर्भात् एव अस्ति। विचार, अभिव्यक्ति, लेखनदक्षता, भाषायाः अधिगमः, सृजनात्मकशक्तिः अर्थात् रचनाशक्तिः इति वक्तुं शक्नुमः। हाँ, यदि किञ्चित् वयं भिन्नरूपेण चिन्तयामः तर्हि प्रश्नः गद्यशिक्षणात् भवति इति अपि वक्तुं शक्नुमः। अतः गद्यशिक्षणे एकम् अङ्कं योजयन्तु। अत्र सम्यक् उत्तरं भवति सृजनात्मकयाः। तथापि कदाचित् प्रश्नः भाषाशिक्षण उद्देश्यं प्रति गच्छति, अतः प्रश्नः अपि कदाचित् ग्रेस् भवितुम् अर्हन्ति। इदानीं पर्यन्तं 9 प्रश्नाः विषयबहिर्भूताः इति वयं ज्ञातवन्तः। व्याकरणसन्दर्भे प्रश्नः अस्ति अस्मत् शब्दस्य षष्ट्यां बहुवचने किं रूपं भवति? अस्मत्, नौ, अस्मासु, अस्माकं षष्ट्यां बहुवचने। जानीमः एव वयं सर्वे। अत्र सम्यक् उत्तरं भवति अस्माकम् इति। व्याकरणसन्दर्भात् इदानीं
षड् प्रश्नः प्रायः जातः एव। पुनश्च अस्ति गङ्गा प्लस् उदकम् इत्यस्य सन्धियुक्तं रूपं किं? गङ्गोदकम् इति भवति। अत्रापि किञ्चित् ध्यानं दातव्यम्। उ इति पदस्य अधः एव ओ आगच्छति, ग आगच्छति। इदानीं सप्तप्रश्नः एव व्याकरणसन्दर्भात् सञ्जातः। पुनश्च भाषा अध्यापकः कया पद्धत्या लेखनकौशलं शिक्षयितुं शक्नोति? कया पद्धत्या लेखनकौशलं इत्युक्ते अत्रापि किञ्चित् चिन्तनीयमस्ति। अयं प्रश्नः पद्धतिसन्दर्भात् अस्ति अथवा लेखनकौशलसन्दर्भात् अस्ति। लेखनकौशलं पाठयति, अतः लेखनसन्दर्भात् एव अस्ति। अतः वक्तुं शक्नुमः अयम् अपि प्रश्नः ग्रेस् भवितुम् अर्हति। 10 प्रश्नः इदानीं तु सञ्जातः एव, यतोहि कौशलसन्दर्भात् एव 10 प्रश्नः भवितव्यं। छात्रान् लेखादीन् पठितुं सूचयित्वा छात्राणां कृते स्पष्टतया लिखितुम् आदेशेन, श्रुतलेखनेन, ज्ञानवर्धकविचाराणां साहाय्येन स्वशब्दैः मातृभाषायां लिखितुम् उक्त्वा सम्यक् उत्तरं छात्राणां कृते सः स्पष्टतया एव लिखितुम् आदेशः ददाति। अनन्तरं सः तेषां लेखनकौशलस्य ज्ञानं वर्धयति। 10 प्रश्नाः सञ्जाताः, ये खलु ग्रेस् भवितुम् अर्हन्ति। सामाजिकविनिमयः इति कस्य सिद्धान्तः? पुनश्च अस्ति सामाजिकविनिमयः प्रश्नः भवति विषयबहिर्भूतः एव। प्रश्नः एतादृशः तु विषयः नास्ति एव। कोल्बर्ग् इत्यस्य बायोगोस्की, इदानीम् 11 प्रश्नः भवति, यः विषयबहिर्भूतः भवति। सम्यक् उत्तरम् अत्र भवति बायोगोस्की इत्यस्य, किन्तु प्रश्नः एव विषयबहिर्भूतः भवति। एकः प्रभावकारी भाषाशिक्षकः छात्राणां सुविधायै किं करिष्यति? प्रश्नः केचन उक्तवन्तः ग्रेस् इति, किन्तु अत्र ग्रेस् न भवति। प्रश्नः भवति भाषाशिक्षणकौशलात् एव वक्तुं शक्नुमः, किन्तु तत्रापि 10 प्रश्नाः इदानीं पर्यन्तं 10तः अधिकप्रश्नाः एव भाषाशिक्षणकौशलात् अभवन् एव। एकः प्रभावकारी भाषाशिक्षकः छात्राणां सुविधायै किं करिष्यति? अध्यापकस्य कथनसमयस्य वर्धनं करिष्यति, सः अधिकं वदिष्यति, येन छात्राः अपि किम् अधिकमपि श्रोष्यन्ति, अनन्तरं वक्तुमपि समर्थाः भविष्यन्ति इति अत्र चिन्तनं वर्तते। भाषायाः कृते तथापि प्रश्नः ग्रेस् भवितुम् अर्हति एव। अग्रिमप्रश्नः, भाषायाः कृते का शिक्षणपद्धतिः अस्ति? भाषाशिक्षणाय सर्वाधिका उत्तमा पद्धतिः का इति प्रश्नः अस्ति। प्रेरणापद्धतिः, रुचिपद्धतिः, चयनपद्धतिः, सर्वा अपि पद्धतयः। सम्यक् उत्तरं सर्वा पद्धतिः एव चलति भाषाशिक्षणाय। मत्तगजेन्द्रान् अपि कः समाकर्षति? प्रश्नः अनुच्छेदसन्दर्भात् अस्ति, अतः ग्रेस् भवितुम् अर्हति। इदानीं 11 प्रश्नः अथवा 12 अभवत् एव, ये प्रश्नाः विषयबहिर्भूताः सन्ति। स्यन्दने इति पदस्य कः अर्थः? वृक्षे, रथे, आदने, मार्गे। उत्तरं तु वयं जानीमः एव, नास्ति शङ्का तत्रापि। अयं प्रश्नः अपि अनुच्छेदसन्दर्भात् अस्ति, अतः अत्रापि एकं ग्रेस् भवितुम् अर्हति। इदानीं प्रायः 12 अङ्कानां ग्रेस् अभवत् एव, यतोहि अनुच्छेदः नास्ति। पुनश्च प्रश्नः अस्ति भाषासन्दर्भात् एव, अर्थात् भाषाकौशलसन्दर्भात्। काव्य एका भाषाशिक्षिका अस्ति, सा विषय अनुगुणं शब्दानाम् आहरणं कर्तुं तेषां प्रति सहगामी शब्दानां च आहरणं कर्तुं छात्रान् निर्दिशति। एषा पद्धतिः कथ्यते शब्दजालपद्धतिः, शब्दक्रीडा, विन्यासः इति, अथवा शब्दनिर्माणम्। उत्तरं तु जानीमः एव, संशयः नास्ति एव अस्माकम्। अत्र समुचितविकल्पः भवति शब्दक्रीडा इति। शब्दक्रीडा एव सः कारयति, शब्दक्रीडाद्वारा छात्रान् मनोरञ्जनमेव करोति। अग्रिमप्रश्नः व्याकरणसन्दर्भात्। अयं प्रश्नः अपि ग्रेस् भवितुम् अर्हति, यतोहि पुनश्च प्रश्नः अस्ति भाषाशिक्षणकौशलात् एव। भानु इति शब्दस्य सप्तम्यां द्विवचने किं भवति? भानो, भान्वौ, भानोः, भान्वोः इति सप्तमी द्विवचने किं रूपम् अत्र भवति? व्याकरणसन्दर्भात् इदानीं पर्यन्तं व्याकरणसन्दर्भात् 7 प्रश्नाः आसन्। इदानीं प्रश्नः भवति पुनश्च व्याकरणं भान्वः इति भवति एव, अत्र सम्यक् उत्तरम्। 8 प्रश्नः व्याकरणसन्दर्भात् सञ्जातः एव। अग्रिमप्रश्नः, अयं प्रश्नः वर्तते संस्कृतकवीनां योगदानं सन्दर्भातः अस्ति। इदानीं 4 प्रश्नाः आसन्। पञ्चमप्रश्नः, कालिदासेन विरचितं खण्डकाव्यं जानीमः एव, ऋतुसंहारः। अग्रिमप्रश्नः, 5 प्रश्नः अभवत् एव, 5 प्रश्नः सञ्जाताः। उदच् इति शब्दस्य स्त्रीलिङ्गे किं रूपं भवति? लिङ्गसन्दर्भात् एव प्रश्नः अस्ति। उदीचि इति अत्र सम्यक् उत्तरमेव भवति। अतः व्याकरणसन्दर्भात् 8 प्रश्नः। अग्रे, बहु प्लस् इयसुन् किं भवति? बहु प्लस् इयसुन् किं भवति इति प्रश्नः अस्ति। भूयन्स् इति अत्र सम्यक् उत्तरं भवति। इदानीं व्याकरणसन्दर्भात् 9 प्रश्नः।
प्रायः प्रश्नः एव भाषाकौशलात् एव अस्ति। पद्धतितः बहु न्यूनः प्रश्नः, गद्यपद्यशिक्षणात् अपि न्यूनः प्रश्नः। अग्रे पश्यामः। शिक्षा कक्षायां शिक्षार्थीनां कृते अवसरप्रदानं महत्त्वम् अस्ति। मूल्याङ्कनं कर्तुं, दोषान् न्यूनीकर्तुं, अनुकरणं कर्तुम् अथवा वार्ताविनिमयं कर्तुम्। अत्र सम्यक् उत्तरं भवति वार्ताविनिमयं कर्तुं किं भवति तत्र अवसरस्य महत्त्वम् आवश्यकं भवति। पुनश्च भाषाशिक्षणस्य महत्त्वसन्दर्भात् भवति। अतः इतोपि एकः प्रश्नः एव ग्रेस् भवितुम् अर्हति। 14 अङ्कानि इति वक्तुं शक्नुमः। भाषा अधिगमार्थं कण्ठस्थीकरणस्य अङ्गरूपेण भाषाशिक्षणस्य कः उपागमः स्वीकरोति? व्याकरण अनुवादपद्धति पद्धतिसन्दर्भात् पुनश्च एकः प्रश्नः इति चिन्तयितुं शक्नुमः। व्याकरण अनुवादपद्धति अथवा क्षणमेकं संपूर्ण शारीरिक प्रतिक्रिया संप्रेषणात्मक उपागमः संरचनात्मक उपागमः। अत्र सम्यक् उत्तरम् एव भवति व्याकरण अनुवाद पद्धति इति। व्याकरण अनुवादपद्धत्याः किं भवति? अहमपि किञ्चित् स्पष्टं नास्मि अस्मिन् उत्तरे, यतोहि अनुवादपद्धत्यां तु कण्ठस्थीकरणस्य कदाचित् आवश्यकता अपि न भवति, किन्तु अत्र आवश्यकताविषये लिखितम् अस्ति। तथापि भवतु, किन्तु पद्धतिसन्दर्भात् द्वितीयः प्रश्नः भवति अयं प्रश्नः। अतः पद्धतिसन्दर्भात् प्रश्नत्रयम् अभवत्। इदानीं पुनः व्याकरणसन्दर्भात् नवप्रश्नः तु सञ्जातः एव। युष्मत् शब्दस्य तृतीय एकवचने किं भवति जानीमः एव, अधिकं चर्चां न करोमि। एवं प्रकारेण व्याकरणसन्दर्भात् 10 प्रश्नः सञ्जातः। अग्रे अस्ति कवीनां सन्दर्भे त्रिविक्रमभट्टस्य नामान्तरं कः अस्ति इति। त्रिविक्रमभट्टस्य नामान्तरं किम् अस्ति? यमुना त्रिविक्रम इति तस्य अन्यनाम भवति। एवं प्रकारेण 6 प्रश्नः संस्कृतकवीनां सन्दर्भे अभवत् एव। कादम्बरी केन विरचितं? जानीमः सर्वे एव, बाणभट्टेन विरचितम् इति। अतः 7 प्रश्नः सञ्जातः कवीनां सन्दर्भे। मातृभाषा आधारित बहुभाषावादः किं भवति? पुनश्च अस्ति तथैव एषः अपि प्रश्नः अपि भवितुम् अर्हति पद्धतिसन्दर्भात् इति वक्तुमपि शक्नुमः वयं। पद्धतिसन्दर्भात् वक्तुं शक्नुमः। 4 विकल्पाः अपि अत्रापि सन्ति। प्रथमं मातृभाषा अधिगमः, तदनन्तरम् अधिकानां भाषाणां प्रयोगः, केवलं मातृभाषया अधिगमः, मातृभाषया माध्यमेन एव अधिगमः, अनेकासां भाषाणां वैदेशिकभाषाणां च मातृभाषारूपेण अध्ययनं। समुचितविकल्पः प्रथमः इति यत्र लिखितमस्ति एव। प्रथमं मातृभाषा अधिगमः, तदनन्तरम् अधिकानां भाषाणां प्रयोगः, मातृभाषा आधारित बहुभाषावादः एव एकं भिन्नं चिन्तनं वक्तुं शक्नुमः। अयं प्रश्नः अपि भाषाशिक्षणसन्दर्भात् अस्ति। अतः इतोपि एकः प्रश्नः 15 प्रश्नः एव इदानीं ग्रेस् रूपेण वयं प्राप्तुं शक्नुमः। अग्रे पुनश्च अस्ति शतकत्रयं कस्य कृति वर्तते? शतकत्रयं भवति भर्तृहरेः एव कृति भवति। अतः इदानीम् इतोपि एकः प्रश्नः भवति संस्कृतसाहित्यक्षेत्रे कवीनां दानसन्दर्भात् एव। अन्ते वदामि कस्मिन् सन्दर्भात् कति प्रश्नाः अवशिष्टाः आसन्। वापीं स्नातुम् इतो गतांसि एतं प्रकारेण इति कस्मिन् ग्रन्थे अस्ति? वक्तुं शक्नुमः एतद् अपि ग्रेस् इति, किन्तु कदाचित् न भवति, यतोहि प्रश्नः अस्ति संस्कृतसाहित्यक्षेत्रे कवीनां सन्दर्भात्। सम्पूर्णकाव्यमध्ये प्रवेशं कृतवान्। अतः अत्र समुचितम् उत्तरं तु भवति अत्र अमूरशतके इति, किन्तु अत्रापि ग्रेस् इति वक्तुं न शक्नुमः, यतोहि कवीनां दानसन्दर्भे आसीत्, किञ्चित् विषये प्रविष्ट कृतवान्, अतः वक्तुं न शक्नुमः। तथापि भवतु। अग्रिमप्रश्नः नैषधीयचरितं कस्य कृति अस्ति? हर्षवर्धन, श्रीहर्ष, हर्षस्य, राज्यवर्धनस्य। सम्यक् उत्तरं श्रीहर्षस्य इति वक्तुं शक्नुमः। श्रीहर्षस्य एव कृतिः भवति नैषधीयचरितम्। इदानीं नवप्रश्नः सञ्जातः संस्कृतसाहित्यक्षेत्रे कवीनां सन्दर्भात्। पुनश्च अस्ति व्याकरणसन्दर्भे प्रायः 9 प्रश्नाः आसन्। इदानीम् अन्तिमः प्रश्नः अस्ति सेजुक्त अयनम् इत्यस्य सन्धियुक्तं रूपं भवति किम्? अत्र सम्यक् उत्तरं भवति शयनम् इति, द्वितीयविकल्पः एव। एवं प्रकारेण 10 प्रश्नाः व्याकरणसन्दर्भात् अभवन् एव। इदानीं पश्यामः के प्रश्नाः कस्मात् सन्दर्भात् नाम न आसीत् इति। गद्यसन्दर्भात् एव एकः अनुच्छेदः आसीत्, पद्यं तु न आसीत् एव। अतः अत्र प्रायः 10 अङ्कान् अवश्यम् अस्माकं प्राप्तव्यं। द्वितीय किम् अस्ति? पुनः व्याकरणसन्दर्भे 10 प्रश्नाः आसन्। पुनश्च पद्धति, पुनश्च गद्यपद्यशिक्षणपाठ्ययोजना
पद्धतितः प्रश्नत्रयं पुनश्च गद्यपद्यतः अपि प्रश्नत्रयं पुनश्च कवीनां दानसन्दर्भे 9 प्रश्नाः आसन्। एवं प्रकारेण प्रश्नपत्रे बहवः त्रुटयः आसन्। अतः भवन्तः एतस्मिन् विषये मेल् अपि कर्तुमेवं पूर्वमपि उक्तवान्। या समस्याः सन्ति तासां विषये भवन्तः सूचयन्तु, स्वस्य हक् अपि भवन्तः वदन्तु। पुनः मिलामः अग्रिमसत्रे, तत्र इतोपि अन्यस्मिन् विषये चर्चां कुर्मः। धन्यवादः।